नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय सिद्धान्तकौमुदीं शेषाय गुणराशये इदानीं अग्रिमसूत्रं वर्तते प्रत्ययः इति। तदेव सूत्रं खलु, प्रत्ययः इति। इदमपि नैव भोः, अनन्तरं सूत्रं प्रत्ययः इति सूत्रं वर्तते। किं वर्तते? ज्ञाप्रातिपदिकात् इति सूत्रं वर्तते वा? भवतु, ज्ञाप्रातिपदिकात् इत्येव सूत्रं पाठयामः इदानीं। ज्ञाप् प्रातिपदिकात् इति। ज्ञाप् प्रातिपदिकात् इति सूत्रस्य अयम् अभिप्रायः ञन्तात् आबन्तात् प्रातिपदिकात् आपञ्चमपरिसमाप्तेः अधिकारः इति। एवं खलु? सम्यक् न श्रूयते? इदानीं श्रूयते वा? ज्ञाप्रातिपदिकात् इति सूत्रस्य अयम् अभिप्रायः ञन्तात् आबन्तात् प्रातिपदिकात् इति आपञ्चमपरिसमाप्तेः अधिकारः इति। इदम् एकपदात्मकं सूत्रं वर्तते। तत्र विग्रहवाक्यम् एवं भवति सूत्रस्य नीच अवगतं? नीच आप् च प्रातिपदिकञ्च एतेषां समाहारः ज्ञाप्रातिपदिकम्। पुनरेकवारं वदामि, नीच आप् च प्रातिपदिकञ्च एतेषां समाहारः ज्ञाप्रातिपदिकम्। तस्मात् ज्ञाप्रातिपदिकात् इति विग्रहवाक्यं भवति। अत्र पूर्वमेव प्रातिपदिकं नाम अर्थवत् अधातुः इति सूत्रे तावत् प्रातिपदिकम् इत्यस्य अर्थः उक्तवन्तः। अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इति। प्रातिपदिक इत्युक्ते कः इत्युक्तवन्तः। परन्तु इदानीम् अत्र नी एवं आ इति पदद्वयं वर्तते। तस्य कः अर्थः इत्युक्ते नी इत्युक्ते न केवलं नी इति प्रत्ययः, किन्तु नीप् नीष् नीन् इति एते स्त्रीलिङ्गबोधकप्रत्ययाः इति कथ्यन्ते। तत्र स्त्रीप्रत्ययप्रकरणम् इति आयाति, तत्र एते प्रत्ययाः आगच्छन्ति। अर्थात् इदानीं नीप् नीष् नीन् एते स्त्रीलिङ्गप्रत्ययद्योतकः, स्त्रीलिङ्गबोधकप्रत्ययाः। एवं आ इत्युक्ते आप्, तत्र आ इत्युक्ते आ इत्यस्य टाप् डाप् चाप् इति आ इति स्वीकर्तव्यं। टाप् डाप् चाप् एते प्रत्ययाः इत्यर्थः। तत्र अन्ते ङीप् ङीष् इत्यादिषु अन्ते विद्यमान हल् वर्णस्य हलन्त्यम् इति सूत्रेण इत्संज्ञायां सत्यां
तस्य लोपः इति लोपः भवति, तथा च ङी इति, एवमेव आ इति तत्र स्थितिः भवति, एतयोः स्थितिः भवति। तथा च अस्य सूत्रस्य अयम् अभिप्रायः वर्तते। इदानीम् इदं सूत्रम् अधिकारसूत्रं वर्तते। अधिकारसूत्रं कियत्पर्यन्तम् इत्युक्ते इदं सूत्रं चतुर्थाध्यायस्य अन्तिमपर्यन्तं, चतुर्थाध्यायस्य आरम्भात् अग्रे प्रत्ययः परश्च इति सूत्रं भवति। अग्रे तावत्पर्यन्तं, तावत्पर्यन्तम् इत्युक्ते तत्रतः चतुर्थाध्यायम् आरभ्य अन्तिमपर्यन्तम् इदम् अधिकारसूत्रं भवति। अधिकारसूत्रं तथा च एवं भवति सर्वत्र उत्तरत्र सूत्रेषु इदं सूत्रम् अनुवर्तते। अधिकारः नाम अनुवर्तते इत्यभिप्रायः। अधिकारः इत्युक्ते अनुवर्तते, उत्तरसूत्रजालेषु अनुवर्तते इत्यभिप्रायः। तथा च अग्रिमसूत्रे किं भवति, सौजसमौच्चष्टाभ्याम् इति सूत्रे तत्र किं भवति इत्युक्ते ञन्तात् आबन्तात् प्रातिपदिकाच्च स्वौजसमौट् इत्यादि प्रत्ययाः स्युः इत्यभिप्रायः भवति। एवम् अभिप्रायः। तथा च अस्य सूत्रस्य एवम् अभिप्रायः भवति इति। अवगतं वा? अनन्तरं वक्ति प्रत्ययः इति खलु सूत्रम्। प्रत्ययः आपञ्चमपरिसमाप्तेः अधिकारोऽयम् एकपदात्मकं सूत्रम्। इदम् एकपदात्मकं सूत्रम्। अत्र अधिकारसूत्रं वर्तते। इदं सूत्रम् इदं कियत्पर्यन्तम् अधिकारसूत्रम् इत्युक्ते आपञ्चमपरिसमाप्तेः। अत्र अर्थात् इदं सूत्रं तृतीयाध्यायस्य प्रथमपादे प्रथमं सूत्रं, तत आरभ्य आपञ्चम अर्थात् पञ्चमाध्याय अन्तिमपर्यन्तम् अधिकारसूत्रं भवति इदम्। एवञ्च अधिकारसूत्रं नाम स्वदेशे अर्थशून्यत्वे सति, अधिकारसूत्रं नाम स्वदेशे अर्थशून्यत्वे सति उत्तरोत्तरसम्बन्धित्वम् इत्यभिप्रायः। अर्थात् स्वदेशे प्रत्ययः इति सूत्रे किमपि तत्र वाक्यार्थं न जनयति। वाक्यस्य अर्थः कः इति इत्यादि तत्र वाक्यार्थं न जनयति, अपि तु उत्तरोत्तरसम्बन्धित्वम्, उत्तरोत्तरे प्रत्ययः परश्च इति अनुवृत्तिः भवति इत्यभिप्रायः। एवम् अस्य सूत्रस्य एवं प्रत्ययः इत्युक्ते सु औजसु इत्यादयः प्रत्ययाः इत्यभिप्रायः। अनन्तरं सः प्रत्ययः कुत्र भवति? पूर्वे भवति, अर्थात् प्राग् भवति, प्रकृतेः प्राग् भवति अथवा परे भवति इति प्रश्ने तत्र वक्ति सूत्रं परश्च इति। अयमपि तथा इति। अयमपि तथा इत्युक्ते अयमभिप्रायः आपञ्चमपरिसमाप्तेः अधिकारः, अधिकारोऽयम् इति। इदं परश्च इति सूत्रं द्विपदात्मकं सूत्रं वर्तते। द्विपदात्मकं सूत्रम्। इदमपि सूत्रं कियत्पर्यन्तं भवति? आपञ्चमपरिसमाप्तेः। अर्थात् तृतीयाध्यायस्य प्रथमपादे द्वितीयं सूत्रं, तत आरभ्य उत्तरत्र सर्वत्रापि परश्च परश्च इति अनुवृत्तिः भवति इत्यभिप्रायः। तथा च इदानीं सूत्रार्थः स्वौजसमौच्चष्टाभ्याम् इति सूत्रं भवति। तत्सूत्रस्य अर्थः एवं भवति। इदानीं एतानि अधिकारसूत्राणि सर्वत्र अनुवर्तन्ते। तथा च ञन्तात् आबन्तात् प्रातिपदिकाच्च स्वौजसमौट् इत्यादि प्रत्ययाः स्युः परश्च इति। एवञ्च प्रत्ययाः स्युः परश्च इति सर्वत्रापि अनुवृत्तिः भवति इत्यभिप्रायः। एवम् अवगतं वा? तथा च अग्रिमसूत्रं वर्तते स्वौजसमौच्चष्टाभ्यां विस्ङेभ्यां व्यस् ङसिभ्यां व्यस् ङस् ओस् आम् ञोस् सुपु ङी ओस् सुपु इति।
तत्र एकपदात्मकं सूत्रं वर्तते इदम् एकपदात्मकं सूत्रं तत्र सूत्रस्य एवं विग्रहवाक्यं भवति सूच औच जश्च आंच औच्च शश्च टाच भ्यांच बिश्च नीच भ्यांच भ्यश्च एतेषां समाहारः सौजसमौच्चष्टाभ्यां विस्ञेभ्यां व्यस्ञसिभ्यां व्यस्ञस्योस्सुपु इति श्वः श्वः इदं सूत्रं कंठस्थीकरणं कृत्वा वदन्तु पुस्तकं दृष्ट्वा मा वदन्तु कंठस्थीकृत्य वदन्तु एवं तथा च सु इत्यादि कति प्रत्ययाः सन्ति तत्र 21 प्रत्ययाः सन्ति 21 प्रत्ययाः तथा च सु इत्यादि 21 प्रत्ययाः परः भवन्ति इति इत्यभिप्रायः प्रत्ययाः परे भवन्ति ञन्तात् आबन्तात् प्रातिपदिकाच्च परे भवन्ति इति अस्य सूत्रस्य अभिप्रायः इति भवतु अद्य अलम् एतावदलं श्वः वदन्तु अनन्तरम् अग्रे पाठयामः भवतु श्वः प्रातः यदि चिन्तनं वदन्ति चेत् अग्रे गच्छामः भवतु समीचीनं हरे नमः भवतु शुभरात्रिः भवतु